मंत्र खत्म होने से पहले दुश्मन का दिमाग खराब हो जाएगा। वैसे तो इन पापी दुश्मनों का दिमाग हमेशा खराब ही रहता है भक्तों, क्योंकि इनके शैतानी दिमाग में शैतानों वाली सभी हरकतें मौजूद होती हैं। लेकिन आज के इस मंत्र के प्रभाव से आपके सभी दुष्ट दुश्मनों का दिमाग अचानक खराब हो जाएगा। अगर पापी शत्रुओं की विनाश लीला पर गौर किया जाए तो शत्रु प्रजाति के लोगों का विनाश का मुख्य कारण उनके अंदर की ईर्ष्या, द्वेष और जलन की भावना होता है भक्तों, जो किसी की तरक्की को देखकर इनके अंदर उत्पन्न होता है। आज का ये मंत्र आपके जीवन में अनेकों बदलाव लाएगी। तरक्की होने के साथ साथ आपके जीवन में सुख सुविधाओं में बढ़ोतरी होता देख आपके शत्रुओं का दिमाग खराब होने के साथ साथ उस पापी दुष्ट शत्रु का सब चीज खराब हो सकता है भक्तों। इसके लिए आप धैर्य के साथ नियम अनुसार हनुमान जी की साधना भक्तिभाव से करके देख लें भक्तों, क्योंकि हनुमान जी इस कलिकाल में अपने भक्तों के दुखों को निवारण करने के लिए बहुत ही जागृत रहते हैं। जो भी भक्त सच्चे दिल से हनुमान जी को याद करते हैं, उनकी सभी बाधाएं दूर होकर जीवन सुखों से परिपूर्ण हो जाता है। अगर आप भी किसी धनवान, बलवान या क्रूर बाहुबली जैसे पापी शत्रु को अपने जीवन से दूर रखना चाहते हैं तो मंत्र उच्चारण पाठ को सुनते समय शत्रुओं से मुक्ति और सभी मनोकामनाओं की पूर्ति करने की विनती पवन पुत्र हनुमान जी से करते हुए मंत्र संख्या के अनुसार मंत्र उच्चारण पाठ को पूरा 108 बार जरूर सुने। हनुमान जी के इस अत्यंत प्रभावशाली गुप्त मंत्र के प्रभाव से आपका शत्रु अतिशीघ्र आपसे दूर होकर अपने कर्मों का फल भुगतने लगेगा और आपका जीवन प्रगति पथ पर अग्रसर होने लगेगा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रें नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। आं ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यात्नुमास्ताय दुःखक्षय करो भाव। ॐ ऐं ह्रीं श्रीं नमो भगवते हनुमते मम कार्येषु ज्वल ज्वल प्रज्वल प्रज्वल असाध्यं साधय साधय मा रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा। अगर आप इस वीडियो से संतुष्ट हैं और आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को सुखमय बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य रखें और सही कर्म करते रहें। हनुमान जी आपके सभी शत्रुओं को आपसे दूर करके आपकी सभी मनोकामनाओं की पूर्ति अवश्य करेंगे भक्तों। सियावर रामचंद्र की जय। पवनसुत हनुमान की जय, बगल में लखन लाल की जय, जय जय सीताराम, जय बालाजी महाराज, जय बागेश्वर धाम सरकार।